प्रस्तुत है महाकवि कालिदास प्रणीतम मेघदूतम। उत्तर मेघ। विद्युतन्तं ललितवनितासेन्द्रचापं सचित्रः संगीताय प्रहतमुरजः स्निग्धगम्भीरघोषम् अन्तस्तोऽयं मणिमयभुवस्तुङ्गमभ्रलेहाग्रः प्रासाद्वास्तां तुलयेतुमलं यत्र तैस्तैर्विशेषैः हस्ते लीलाकमलमलके बालकुन्दानुविद्धिं विद्धं नीत्वालोध्य पाण्डुतामानने श्रीः चूडापाशे नवकुरबकं चारुकर्णे शिरीशं सीमन्ते च त्वदुपमगजं यत्र नीपं मधूनां यत्रोन्मत्तभ्रमरमुखरः पादपा नित्यपुष्पः हंसश्रेणीरचितरशना नित्यपद्मानलिन्यः केकोत्कण्ठा भवनशिखिनो नित्यभास्वात्कलापा नित्यज्योत्सनः प्रतिहततमोवृत्तिरम्यः प्रदोषः आनन्दोत्थं नयनशैलं यत्र नान्यैर्निमित्तैः नान्यस्तापः कुसुमसरजादिष्टसंयोगसाध्यात् नाप्यन्यस्मात् प्रणयकलहादिविप्रयोगोपपत्तिः वित्तेषाणां न च खलु वयो यौवनादन्यदस्ति यस्यां यक्षाः सितमणिमया यान्तेत्यहर्मस्थलानि ज्योतिष्छायाकुसुमरचितान्युक्तमश्रीसहायः आसेवन्ते मधुरतिफलं कल्पवृक्षप्रसूतं त्वद्गम्भीरध्वनिषु शनकैः पुष्परेष्वाहतेषु मन्दाकिन्यः सलिलशिशिरैः सेव्यमाना मरुद्भिः मन्दाराणामनुतटरुहां छायया वायतोषणः अन्वेष्टव्यै कनकशिखता मुष्टिनिक्षेपगूढैः संक्रीडन्ते मणिभिरमरप्रार्थिता यत्र कन्यः निविबन्धोच्छवसितशिथिलं यत्र बिम्बाधराणां सौमं रागादनिभृतकरेष्वाक्षिपत्सु प्रियेषु अर्चितस्तुङ्गानभिमुखमपि प्राप्य रत्नप्रदीपान् ह्रीमूढानां भवते विफलप्रेरणाचूडमुष्टिः नेत्रानीता शतगतिना यद्विमानाग्रभूमिः आलेख्यानां सजलकणिका दोषमुत्पाद्य सद्यः शङ्कास्पृष्टा इव जलमुचस्त्वादृशां जालमार्गैः धूमोद्गारानुकृते निपुणा जर्जरा निष्पतन्ति यत्र स्त्रीणां प्रियतमभुजालिङ्गिनोच्छवासितानाम् अङ्गक्लानि सुरतजनितां तन्तुजालावलम्बः त्वत्संरोधापगमविशदैश्चन्द्रपादैर्निशीथे व्यालुप्यन्ति स्फुटजललवस्यन्दिनश्चन्द्रकान्तः अक्षयान्तरभवननिधया प्रत्यहं रक्तकण्ठैः उद्गायदभिर्धनपतियशः किन्नरै यत्र साधुं वैभ्राजाख्यं विबुधवनिता वारमुख्या सहायः बद्धालापा बहिरुपवनं कामिनो निर्विशन्ति गत्युत्कम्पादलकपतितैर्यत्र मन्दारपुष्पैः पत्रच्छेदैः कनककमलैः कर्णविभ्रंशिभिश्च मुक्ताजालैस्तनपरिसरच्छिन्नसूत्रैश्च हारैः नैषो मार्गः सवितुरुदये सूच्यते कामनीनां वासश्चित्रं मधुनयनयोर्विभ्रमादेशदक्षं पुष्पोद्भेदं सह किशलयैर्भूषणानां विकल्पान् लाक्षारागं चरणकमलन्यासयोग्यं च यस्याम् एकः सूते सकलमबलामण्डनं कल्पवृक्षः पत्रश्यामा दिनकरस्य प्रध्नो यत्र वाः शैलोदग्रास्त्वमिव कनिणो वृष्टिमन्तः प्रवेधात् योधाग्रण्यः प्रतिदशमुखं संयुगे तस्तिवांसः प्रत्यादिष्टाभरणरुचयश्चन्द्रहासव्रणाङ्कैः मत्वा देवं धनपतिसखं यत्र साक्षादवसन्तं प्रायश्चापं नभति भयान् मन्मथः षट्पदज्यं
सभ्रूभङ्गप्रहितनयनैः कामे लक्ष्येष्वमोघैः तस्यारम्भश्चतुरवनिता विभ्रमैरेव सिद्धः तत्रागारं धनपतिगृहान्नुत्तरेणास्मदीयं दूरालक्ष्यं सुरपतिधनुश्चारुणातोरणेन यस्योपान्ते कृतनयनः कान्तया वर्धितो मे हस्तप्राप्यस्तबकनमितो बालमन्दारवृक्ष वापि चास्मिन्मरकतशिलाबद्धसोपानमार्गा हेमच्छन्ना विकचकमलैः स्निग्धवैदूर्यनालैः यस्यास्तोये कृतवशतयो मानसं सन्निकृष्टं नाध्यास्यन्ति व्यपगतशुचिस्त्वामापि प्रेक्ष्य हंसः तस्यात्तीरे रचितशिखरं पेशलैरिन्द्रनीलैः क्रीडाशैलैः कनककदलीवेष्टनप्रेक्षणीयः मद्गेहिन्या प्रिय इति सखे चेतसा कातरेण प्रेक्ष्योपान्तस्फुरिततडितं त्वां तमेव स्मरामि रक्ताशोकश्चलकिशलयः केसराचात्रकान्तः प्रत्यासन्नौ कुरबकवृत्तेर्माधवीमण्डपस्य एकः सख्यास्तव मया वामपादाभिलाषी काङ्क्षन्तयो वदनमदिनां दोहदच्छदनास्यः तन्मध्ये च स्फटिकफला काञ्चनी वाययष्टिः मूले बद्धा मणिभिरनन्ति प्रौढवंशप्रकाशैः तालैः शिञ्जावलयशुभगैर्नर्तितः कान्तया मे या मध्यास्ते दिवस वेगमे नीलकण्ठः सुहृदवः एभिषादो हृदयनिहितैर्लक्षणैर्लक्ष्ययेथा द्वारोपान्ते लिखिते वपुषौ शङ्खपद्मौ च दृष्ट्वा क्षामच्छायां भवनमधुना मद्वियोगेन नूनं सूर्यापायेन खलु कमलं पुष्यति स्वामभिख्यां गत्वा सद्यः कलभतनुतां शीघ्रसम्पातहेतुः क्रीडाशैलै प्रथमकथिते रम्यशानौ निषण्णः अर्हस्यन्तर्भवनपतितां कर्तुर्मल्पभाषं खद्योतालीविलसितनिभां विद्युदुन्मेषदृष्टिं तन्वीश्यामा शिखरदशना पक्वबिम्बाधरोष्टि मध्ये श्यामा चकते हरिणी प्रेक्षणा निम्ननाभि सोढीभारादलसगमनास्तोकनम्रास्तनाभ्यां या तत्र साद्युवतविषये सृष्टिराद्येव धातुः तां जानीथा परिमितकथां जीवितं मे द्वितीयं दूरीभूते मयि सहचरे चक्रवाकीमिवैकां गाढोत्कण्ठां गुरुषु दिवसेष्वेषु गत्सतु बालां जातां मन्ये शिशिरमथितां पद्मिनी वान्यरूपां नूनं तस्या प्रबलहृदितोच्छूननेत्रं प्रियाया निःश्वासा नाम शिशिरतया भिन्नवर्णाधरोष्टं हस्तन्यस्तं मुखमसकलव्यक्तिलम्बालकत्वात् इन्दोर्दैन्यं त्वदनुसरणक्लिष्टाकान्तेर्बिभर्ति आलोकेते निपतिपुरासा बलिव्याकुला वा मत्सादृश्यं विरहतनु वा भावगम्यं लिखन्ति पृच्छन्ति वा मधुरवचनां सारिकां पञ्जरवस्थां कच्चिद्भर्तु स्मशिरसिके त्वं हि तस्य प्रियेति उत्सङ्गे वा मलिनवसने सौम्य निक्षिप्य वीणां मदगोत्राङ्कविरचितपदं गेयमुद्गातुकाम तन्त्रीमादानयनशैलैः शारयित्वा कथञ्चेत् भूयो भूयः स्वयमपि कृत्वां मूर्छनां विस्मरन्ति शेषान्मासान् विरहदिवसस्थापितस्यावधेर्वा विन्यस्यन्ति भुवि गणनया देहलीदत्यपुष्पैः मत्सङ्गं वा हृदयनिहितारम्भमास्वादयन्ति प्रायेणेतैरमणविरहेष्वरङ्गानां विनोदः स व्यापारा महनीन तथा पीडयेन्मद्वियोगः शङ्के रात्रौ गुरुतरशुचं निर्विरोधं सखीं ते
मत्सन्देशै शुकयतुमलं पश्चाद्भीं निशीथे तमुन्निद्रामवनिशयनां शोधवातायनस्थ आधिक्षामां विरहशयने सन्निश्चरणैकपार्श्वां प्राचीमूले तन्मिव कलामात्रशेषा हिमांशुः नीता रात्रिक्षण इव मया साधमिच्छारतैर्या तामेवोष्णैर्विरहमहतीमश्रुभिर्यापयन्तीं बादानिन्दोरमृतशिशिराञ्जालमार्गप्रविष्टान् पूर्वप्रीत्या गतमभिमुखं सन्निवृत्तं तथैव चक्षुः खेदात् सलिलगुरुभिः पक्ष्मभिक्षादयन्तीं साभ्रेह्रीमस्थलकमलिनीं नं प्रबुद्धां न सुप्तां निःश्वेषानाधरकिशलयकिलेशिना विक्षिपन्तीं शुद्ध स्नानत्परुषमलकं नूनमागण्डलम्बं मत्संभोगः कथमुपनयेत् स्वप्नोपीति निद्राम् आकक्षन्तीं नयनशैलोत्पीडरुद्धावकाशाम् आद्ये बद्धा विरह दिवसे या शिखादां हित्वा सा पश्चान्ते विगलितशुचां त्वां मयोदवेष्टनीयां स्पर्शक्लिष्टामयतिनमितनखेनासकृत्सारयन्तीं गण्डाभोगात् कठिनविषमामेकवेणीं करेण सा सन्न्यस्ताभरणमबलापेशलं धारयन्ती शय्योत्सङ्गे निहतमसकृदुःखेन गात्रं त्वामप्यस्त्रं नवजलमयं मोचयिष्यत्यवश्यं प्रायः सर्वो भवति करुणावृत्तिराद्रान्तरात्मा जाने सख्यास्तव मयि मनः संभृतस्नेहमस्मात् इत्थं भूतां प्रथमविरहे तामहं तर्कयामि वाचालं मां न खलु सुभगं मन्यभावः करोति प्रत्यक्षं ते निखिलमचिरात् भ्रातरुक्तं मया यत् रुद्धापाङ्गप्रसरमलकैरञ्जनस्नेहशून्यं प्रत्यादेशादपि च मधुनो विस्मृतभ्रूविलासं त्वय्यासन्ने नयनमुपरिस्पन्दिशङ्के मृगाक्ष्या मीनक्षोभाच्च लकुबलय श्रीतुलामेष्यतीति वामश्चायः कररुहपदैर्मुच्यमानो मदीयैः मुक्ताजालं चिरपरिचितं त्याजितो दैवगत्या संभोगान्ते मम समुचितो हस्तसंवाहनानां यास्यत्यूयुरुः सरसकदलीस्तम्भगौरश्चलत्वं तस्मिन् काले जलदयदि वा लब्धनिद्रा सुखा स्यात् अन्वाश्चैनां स्तनितविमुखो याममातं सहस्व मा भूदस्याः प्रणयिनी मयि स्वप्ने लब्धे कथञ्चित् सद्यः कण्ठच्युतभुजलता ग्रन्थिगाढोपगूढं तामुत्थाप्य स्वजलकणिका शीतलेनानिलेन प्रत्याश्वस्तां समभिनवैर्जालकैर्मालतीनां विद्युद्गर्भस्तमितनयनां त्वत्सनाथे गवाक्षे वक्तुं धीरस्तनितवचनैर्मानिनीं प्रक्रमेथः भर्तुर्मित्रं प्रियमविधवे विद्धमामाम्बुवाहं तत्सन्देशहृदयनिहितैरागतं तत्समीपं यो वृन्दानि त्वरयति पथि श्राम्यतां प्रोषितानां मन्द्रस्निग्धैर्ध्वनिभिर्बलावेणिमोक्षोत्सुकानि इत्याख्याते पवनतनयं मैथिलीवोन्मुखीशा त्वामुत्कण्ठोच्छवसितहृदया वीक्ष्य सम्भाव्य चैवं श्रोष्यत्यस्मात् परमवहिता सौम्यसीमन्तिनीनां कान्तोदन्तसुहृदपुनतः सङ्गमात् किञ्चिदूनः तामायुष्मन्मम च वचनादात्मनश्चोपकर्तुं ब्रूया एवं तव सहचरो रामगिर्याश्रमस्थः अव्यापन्नः कुशलमबले पृच्छति त्वां वियुक्तः पूर्वाभाष्यं सुलभविपदां प्राणिनामेतदेव अङ्गेनाङ्गं प्रतनुतनूनां गाढतप्तेन तप्तं शास्त्रेणाश्रुदुतमविरतोत्कण्ठ
मुत्कण्ठितेन उष्णोच्छ्वासं समधिकतरोच्छ्वासेना दूरवर्ती सङ्कल्पयस्तैस्त्रविशिता विशति विधिना वैरिणा रुद्धमार्गः शब्दाख्येयं यदपि किलिते यः सखीनां पुरस्तात् कर्णेलोलः कथयितुं भूदान स्पर्शलोभात् श्रोतिक्रान्तः श्रवणविषयं लोचनाभ्यामदृश्यः त्वामुत्कण्ठा विरचितपदं मुन्मुखे नेदमाह स्वाङ्गास्वङ्गं चकते हरिणे प्रेक्षणे दृष्टपातं वक्त्रच्छायां शशिनशिखिनां बर्हिभारेषु केशान् उत्पश्यामि प्रतनुषु नदीवीचिषु भ्रूविलासान् हन्ते कस्मिन् क्वचिदपि न चेत् चण्डी सादृश्यमस्ति त्वामालिख्य प्रणयकुपितं धातुरागैः शिलायाम् आत्मानं ते चरणपतितं यावदिच्छामि कर्तुम् अस्त्रैस्तावन्मुहुरुपचितैर्दृष्टिरालुप्यते मे क्रूरस्तस्मिन्नपि न सहते सङ्गमं नौ कृतान्तः मामाकाशप्रणहितभुजं निर्दयाश्लेषहेतुः लब्धायास्ते कथमपि मया स्वप्नसन्दर्शनेषु पश्यन्तीनां न खलु बहुशो न स्थली देवतानां मुक्ता स्थूलास्तरुकिशलयेष्वश्रुलेशा पतन्ति भित्त्वा सद्यः किशलयपुटान् देवदारुद्रुमाणां ये तत्क्षीरस्रोते सुरभयो दक्षिणेन प्रवृत्तः आलिङ्ग्यन्ते गुणवती मया तैस्तुषाराद्रिवातः पूर्वं त्रिपष्टं यदि किल भवेदङ्गमेभिस्तवेति संक्षिप्येत षड एव कथं दीर्घयामा त्रियामा सर्वावस्था स्वहरति कथं मन्दमन्दातपं स्यात् इत्थं चेतश्चटुलनयने दुर्लभप्रार्थनं मे गाढोष्माभिकृतमशरणं त्वद्वियोगव्यथाभिः नन्वा त्वामानं बहु विगणयन्नात्मनैवावलम्बे तत्कल्याणी त्वमपि नितनां मागमः कातरत्वं कस्यात्यन्तं सुखमुपनतं दुःखमेकान्ततो वा नीचर्गच्छत्युपरि च दशाचक्रनेमिक्रमेण शापान्तो मे भुजगशयनादुत्थितैः सारङ्गपाणौ शेषान् मासान् गमय चतुरो लोचने मीलयित्वा पश्चादावां विरहगुणितं तां तमात्माभिलाषं निर्वेक्ष्यावः परिणतशरश्चन्द्रिकासु क्षपासु भूयश्चाह त्वमपि शयने कण्ठलग्ना पुरा मे निद्रां गत्वा किमपि रुदति सस्वरं विप्रबद्धा सान्तर्हासं कथितमसकृत्य पृच्छतश्च त्वया मे दृष्टः स्वप्ने कितव रमयन् कामपि त्वं मयेति एतस्मान् मां कुशलिनमभिज्ञानदानाद्विदित्वा मा कौलीनादसितनयने मय्य विश्वासिनी भूः स्नेहानु किमपि विरहे ध्वंसिनिस्ते त्वभोगात् इष्टे वस्तुन्युपचितरसा प्रेमराशि भवन्ति आश्वास्यैवं प्रथमविरहोदग्रशोकां सखीं ते शैलादाशूत्रनयनवृषोत्खातकूटान्निवृत्तः साभिज्ञानप्रहितकुशलः तदवचोभिर्ममापि प्रातः कुन्दप्रसवशिथिलं जीवितं धारयेतः कच्चित् सौम्य व्यवसितमिदं बन्धुकृत्यं त्वया मे प्रत्यादेशान्न खलु भवतो धीरतां कल्पयामि निःशब्दोऽपि प्रदिशसि जलं याचितश्चातकेभ्यः प्रत्युक्तं हि प्रणयेषु सतामीप्सितार्थक्रियेव एतत् कृत्वा प्रियमनोचितप्रार्थनावर्तिनी मे सौहार्दाद्वा विधुर इति मा मय्यनुक्रोशबुद्ध्या ईष्टान् देशान् जलद विचर प्रावृषा संभृतश्री मा भूदेव क्षणमपि इच्छते विद्युता विप्रयोगः इति उत्तरमेघ।